एतत् सूत्रं चर्च्यते स्म। पुनः स्वरादिगणे ये शब्दाः सन्ति तेषाम् अर्थः दृश्यते स्म अस्माभिः। पुनः कुत्र पर्यन्तं दृष्टमासीत्? वत् पर्यन्तं। सम्यक् अस्ति। अयं वत् अंशः अस्ति खलु, अस्य विषये पुनः विवादः वर्तते। अग्रे यदा वयं पठिष्यामः एतद् अस्ति खलु, अग्रे इत्युक्ते तद्धितश्चात् सर्वविभक्तिः इति सूत्रं दत्तम् अस्ति, क्वचित् एतत् सूत्रं न दत्तम् अस्ति। तस्य प्रसङ्गे एव पुनः तसि वति एतद् यत् पठितम् अस्ति तत् स्वीकृत्य पुनः व्याख्याकारैः अस्य विषये विवादः कृतः वर्तते। इत्युक्ते वत् इत्यस्य पाठः अत्र चिन्त्यम् अस्ति, यतोहि अग्रे भवद्भिः तद्धितश्चात् सर्वविभक्तिः इति सूत्रं निर्मितं, पुनः तत्रापि अयं प्रत्ययः पठितः चेत् अस्य कः अभिप्रायः इत्येवं कश्चन विवादः अस्ति अस्मिन् विषये। सम्यक् अस्ति। किन्तु स्वीकरणीयं कुतश्चिदपि भवतु, किन्तु वत् प्रत्ययान्तस्य इत्युक्ते अव्ययसंज्ञा तु भवत्येव, अयम् अभिप्रायः अस्ति। सम्यक् अस्ति। वदन्तु शुभा भगिनी। अद्य अत्र ब्राह्मणवत् क्षत्रियवत् एतद्वयमपि अत्र अस्ति। एतद्वयमपि एवमेवं वक्तुं शक्यते। किमिति? द्वयं किमर्थम् अत्र दीयताम् इति न ज्ञातव्यम्। किमिति कः प्रश्नः अस्ति तत् पृच्छन्तु स्पष्टतया, मया न ज्ञातम्। ब्राह्मणवत् क्षत्रियवत् एतद्वयं किमर्थम् अत्र उदाहरणं पश्यन्तु। यत् अस्माभिः स्वर इत्यतः आरभ्य स्वर अन्तर् प्रातर् पुनर् एतत् सर्वं पठितमस्ति। अनेन पुनः आनुपूर्वीबोधः अस्ति खलु। प्रातर् इत्यस्य अव्ययसंज्ञा अस्ति, पुनः युगपत् अस्ति, ऋते अस्ति, एतेषाम् अव्ययसंज्ञा अस्ति, यतोहि स्वरादिगणे पठितः। तथैव वत् इत्यपि पठितः। तेन सन्देहः भवितुम् अर्हति खलु, वत् इति आनुपूर्वी कश्चन अव्ययबोधकः वर्तते। अव्यय इत्युक्ते आनुपूर्वी वर्तते, अव्ययस्य बोधं कारयति या सा। किन्तु तथा न भवतु, एतदर्थम् अत्र उदाहरणं दत्तमस्ति यत् वत् इति प्रत्ययग्रहणम् अस्ति। सम्यक् अस्ति। आनुपूर्वी बोधकं पदं सामान्येन नास्ति इति। वैश्यवत् शूद्रवत् इति भवति वा? हाँ, भवितुमर्हति। वत् प्रत्ययान्तः यः अस्ति सः अव्ययसंज्ञकः इति अभिप्रायः अस्ति एतस्य। सम्यक् अस्ति। प्रत्ययबोधकं पदम् अस्ति, एतद् बोधयितुं केवलम् एतदस्ति। अस्तु, अग्रे चलामः इदानीं। ततः परं कः शब्दः अस्ति अत्र? सना। एतदस्ति खलु। कः शब्दः अस्ति? तना। वत् अनन्तरं सना अस्ति। सना इत्यस्य सर्वदा इत्यर्थे प्रयोगः भवति। कस्मिन् अर्थे प्रयोगः भवति? सना सर्वदा इत्यस्मिन् अर्थे प्रयोगः अस्ति अस्य। सम्यक् अस्ति। ततः परं कः शब्दः अस्ति? सनत्। सनत् इत्यपि समानार्थकः शब्दः अस्ति। क्षणमेकम्। सम्यक् अस्ति। एतत् जातम् आसीत्। सना अस्ति खलु, पुनः सनत् अस्ति, द्वयोः समानः अर्थः। अस्तु, कः अर्थः भवति वदन्तु? सर्वदा। सर्वदा इत्यस्मिन् अर्थे एतस्य प्रयोगः अस्ति। ततः परम् अस्ति उपधा। सम्यक्। उपधा इति शब्दः दत्तः अस्ति खलु। एवं तु उपधा अत्र सनात् अपि अस्ति। सना पुनः सनत् अस्ति। ततः परं सनात् अपि सनात्। आम्, क्षणमेकम्। सना अस्ति, पुनः सनत् अस्ति, ततः परं सनात् अपि अस्ति। सनात् इत्यस्यापि समानार्थः अस्ति। सम्यक्। यस्मिन् अर्थे एतद्वयम् अस्ति खलु, तस्मिन्नेव अर्थे सनात् इत्यस्यापि प्रयोगः अस्ति। सम्यक् अस्ति। सनात् इत्यस्य पुनः ऋग्वेदस्य एकम् उदाहरणं दत्तमस्ति। एतत् अशत्रुर्जनुषा सनादसि इत्युक्ते सर्वदा अस्ति, नित्यमस्ति इत्येवं प्रकारेण। पुनः सनत् इत्यस्य सनत् कुमारः इति प्रयोगः क्रियते खलु अस्माभिः।
इत्युक्ते नित्यं ब्रह्मचारी ब्रह्मपुत्र इत्यस्मिन् अर्थे तस्य प्रयोगः अस्ति। तथैव पुनः सना इत्यस्य प्रयोगं पश्यामश्चेत् ऋग्वेदस्यैव उदाहरणम् एतत् दत्तमस्ति। एकं तु उत्तररामचरितम् एतस्यापि दत्तमस्ति। एष धर्मः सनातनः, सना पुनः तनः इत्येवं प्रकारेण अत्र विग्रहः विद्यते। सना भवः इत्युक्ते सर्वदा भवः। पुनः सना भूवन् द्युम्नानि मोत जारिषुः। सना भूवन् इत्युक्ते सदा यद् भवति, सर्वदा यद् भवति अस्मिन् अर्थे पुनः ऋग्वेदे एतस्य प्रयोगः दृश्यते। ततः परम् उपधा शब्दः अस्ति खलु। उपधा इति शब्दः यद्यपि अत्र पठितः, किन्तु उपधा इत्यस्य अव्ययरूपेण प्रयोगः न क्वापि दृष्टः। व्याख्याकारैः एवम् उक्तमस्ति यत् उपधा इत्यस्य प्रयोगः न क्वापि दृश्यते अव्ययरूपेण। सम्यक् अस्ति। तथापि लक्ष्मी व्याख्यायाम् एतत् लिखितमस्ति, उपधा धर्माद्यैर् यत् परीक्षणम् इति अमरकोशोक्तेः इत्येवं प्रकारेण एभिः कश्चन निर्देशः कृतः अस्ति, किन्तु तथा निर्देशः चिन्त्यः अस्ति इति बहुभिः उक्तम् अस्ति। सम्यक् अस्ति। अस्य अर्थः कः भवति? भेदः अपि अर्थः भवति वा अस्य? किम् इति कः अर्थः भवति? भेद भेद भेदार्थे कुत्र प्रयोगः अस्ति? लघु सिद्धांत कौमुदी मध्ये उपधा शब्दस्य अर्थः भेद। भेदः भेदार्थे अस्ति, तस्य प्रयोगः दर्शितः वा? न, प्रयोगः नास्ति, केवलम् अर्थः एव अत्र अस्तु, तर्हि भेदार्थे अङ्गीकुर्वन्तु। अत्र अर्थनिर्देशः नास्ति। मत्पार्श्वे या व्याख्या अस्ति तत्र पुनः एतस्य अर्थनिर्देशः नास्ति। पुनः एतस्य प्रयोगः न क्वापि दृष्टः इत्येवं प्रकारेण एतैः निर्दिष्टम् अस्ति। सम्यक्। उपधा शब्दस्य अस्तु। ततः परं कः शब्दः अस्ति? तिरस् शब्दः अस्ति खलु। तिरस् शब्दः, तिरस् शब्दः कस्मिन् अर्थे भवति? इत्युक्ते तिरः, तिरः इत्येवं तस्य प्रयोगः भवति, यतोहि अयमपि सकारान्तः अस्ति। पुनः वक्रार्थे तिरस् शब्दस्य, तिरस् इति अव्ययशब्दस्य प्रयोगः विद्यते। सम्यक् अस्ति। पुनः तिरस् अन्तर्धौ गोपनार्थे अपि एतस्य प्रयोगः क्रियते इत्येवं प्रकारेण बालमनोरमाकारेण निर्दिष्टः वर्तते अर्थः। सम्यक् अस्ति। उपधा पुनः भेदार्थे अत्रापि दत्तमस्ति। सम्यक् अस्ति। उपधा भेदे एतद् दत्तमस्ति अत्रापि बालमनोरमाकारेण, किन्तु एतस्य प्रयोगः न सन्दर्शितः। अतः इत्युक्ते प्रामाणिकतया भेदार्थे उपधा शब्दस्य प्रयोगं कर्तुम् इच्छामश्चेत् कर्तुं शक्यते अस्माभिः, इयमेव शास्त्राज्ञा। सम्यक्। ततः परम् अग्रे कः शब्दः अस्ति? अन्तरा। अन्तरा शब्दः अस्ति। अन्तरा इत्यस्य पुनः मध्यार्थे प्रयोगः अस्ति। मध्यार्थे प्रयोगः अस्ति, विनार्थे प्रयोगः अस्ति। सम्यक् अस्ति। मध्यार्थे पुनः विनार्थे इत्युक्ते एतद् अन्तरा तद् विना इत्यपि अर्थः भवति। पुनः अन्तरा त्वां मां हरिः मध्यार्थे। पुनः अन्तरा अन्तरेण युक्ते का विभक्तिः भवति? द्वितीया। अस्तु, तत्सर्वम् अस्माभिः कारकप्रकरणे द्रक्ष्यते। पुनः अन्तरा इति यः शब्दः अस्ति सः अव्ययशब्दः विद्यते इत्येवं ज्ञेयम्। ततः परं कः शब्दः अस्ति? तिरस् अनन्तरम् अन्तरा। सम्यक्। अन्तरा। इतः परम् अन्तरेण इत्येव शब्दः अस्ति खलु। अन्तरेण। अन्तरेण इत्यस्यापि विना इत्यर्थे अस्ति, मध्यार्थे प्रयोगः अस्ति। पुनः वर्जनार्थेपि एतस्य प्रयोगः क्रियते। सम्यक् अस्ति। अन्तरेण इत्यस्य। अस्तु। पुनः अन्तरेण इत्यस्य योगे अपि द्वितीया अस्ति। अग्रे चलामः इदानीम्। अन्तरेण युक्ते द्वितीया। पुनः एतस्य उदाहरणानि अपि बहूनि लभ्यन्ते। महाभाष्येपि एतस्य अस्ति। त्वां मां चान्तरेण कमण्डलुः मध्ये। मध्यार्थे एतस्य महाभाष्ये प्रयोगः अयं सन्दर्शितः अस्ति। सम्यक् अस्ति। पुनः
अन्येपि प्रयोगाः यथा मुद्रा राक्षसेऽपि एतस्य प्रयोगः आगतः अस्ति, उत्तररामचरितम् इत्यत्रापि बहुत्र एतस्य प्रयोगः दृश्यते। ततः परं कः शब्दः अस्ति? ज्योक् शब्दः अस्ति। ज्योक् अस्ति खलु? अयं शब्दः अस्ति। दीर्घकालं यावत् अस्मिन् अर्थे एतस्य प्रयोगः अस्ति। दीर्घकालं यावत् ज्योक् शब्दस्य। पुनः एतस्य ऋग्वेदस्य प्रमाणं दत्तम् अस्ति अत्र ज्योक् च सूर्यदृशे। ज्योक् च सूर्यदृशे इत्युक्ते दीर्घकालं यावत् सूर्यदृशे इत्येवं प्रकारेण अस्य अर्थः अस्ति। पुनः छान्दोग्य उपनिषदि अपि एतस्य उदाहरणं सन्दर्शितम् अस्ति। वेदेषु अस्य प्रयोगः अस्ति, लोके एतस्य प्रयोगः न दृश्यते। अयम् अभिप्रायः। सम्यक् अस्ति? ज्योक् इत्यस्य कः अर्थः जातः? दीर्घकालः। ततः परं कः शब्दः अस्ति? कम्। कम् शब्दः अस्ति खलु? एतत् पुनः जलस्य पर्यायभूतः। कम् जले, जलार्थे अस्ति। अम्बु जलं। सम्यक् अस्ति? पुनः कञ्जं कमलस्य कृते अस्ति। भगिनी, आं वदन्तु। कम् शब्दस्य सुखार्थे अपि प्रयोगः दृश्यते वा? कं वारि मूर्ध निन्दा सुखेषु। आम् अस्ति। चतुर्षु अर्थेषु एतस्य निर्देशः अस्ति। जलार्थे अस्ति, पुनः मूर्धनि, मूर्धार्थे अस्ति, पुनः निन्दार्थे, मूर्ध पुनः निन्दार्थे अस्ति, पुनः सुखार्थे अस्ति। एतेषु चतुर्षु अर्थेषु कम् इत्यस्य प्रयोगः दृश्यते। सम्यक् अस्ति? पुनः सुखार्थे एतस्य पश्यन्तु। कं युः। कं युः इत्युक्ते कं सुखम् अस्ति अस्य इति उच्यते। कं युः। सम्यक्? सुखी एतस्य कृते कं युः इति पर्यायशब्दः अस्ति। सुखार्थे अत्र प्रयोगः अस्ति। सम्यक् अस्ति? पुनः मूर्धनि, एतद् मूर्ध अर्थे अस्ति खलु? मूर्धार्थे तस्य शिरसि इति पर्यायः स्वीकृतः अस्ति। कं शिरसि जायन्त इति कञ्जाः अर्थात् केशाः। सम्यक्? एवं प्रकारेण अस्य प्रयोगः अस्ति। पुनः जलार्थे इति कं जले जायत इति कञ्जं। कमलस्य कृते प्रयुज्यते खलु कञ्जपुष्पम्। अतः इत्युक्ते एवं प्रकारेण एतस्य प्रयोगाः अस्माभिः द्रष्टव्याः। ततः परं कः शब्दः अस्ति? शम्। शम् अस्ति खलु? सुखार्थे अस्ति, पुनः सुखे इत्येव निर्देशः अस्ति अत्र, किन्तु अपरत्र एतस्य पुनः आम् सुखार्थे कल्याणार्थे इत्येवं प्रकारेण पर्यायः अपि कृतः वर्तते, किन्तु सुखार्थेन एतस्य बाहुल्येन प्रयोगः दृश्यते शम् इत्यस्य। सम्यक् अस्ति? यथा शङ्करः अस्ति खलु? शं कल्याणं करोति, अत्र कल्याणार्थे प्रयोगः अस्ति। सम्यक् अस्ति? पुनः शं सुखम् अस्ति अस्य इति शम्युः सुखी। शम्युः इत्यस्य कः अर्थः? सुखी। अतः शं शब्दस्य सुखार्थे प्रयोगः अस्ति। सम्यक् अस्ति? अग्रे चलामः। शम् इति अस्ति सुखार्थे कल्याणार्थे वा एतस्य प्रयोगः अस्ति इति वक्तुं शक्यते अस्माभिः। ततः परं कः शब्दः अस्ति? सहसा। सहसा इत्युक्ते अस्माभिः एतस्य प्रयोगः ज्ञायते एव। सहसा विदधीत न क्रियात् इत्युक्ते झटिति एव किमपि न कर्तव्यम्। एतदस्ति खलु सहसा, अचानक से। सम्यक् अस्ति? सहसा इत्यस्य स्पष्टः अस्ति खलु? पुनः विचारं विना इत्यस्मिन् अर्थेपि एतस्य प्रयोगः दृश्यते। सम्यक् अस्ति खलु? एतत् पुनः किरातार्जुनीयस्य पङ्क्तिः अस्ति। एतस्य इत्युक्ते विचारं विना, पुनः सहसा इत्युक्ते अचानक से झटिति एव इत्येवं प्रकारेण वक्तुं शक्नुमः। सम्यक् अस्ति? ततः परं विना शब्दः अस्ति। विना इत्यस्य प्रयोगः क्रियते खलु अस्माभिः, रामं विना। विना अयमपि अव्ययशब्दः अस्ति। पुनः एतस्य स्वरादिगणे पाठः अस्ति। सहसा पुनः विना। विना इतः परं कः शब्दः अस्ति अत्र? विना। विना इतः परं नाना इति शब्दः अस्ति खलु? नाना शब्दः।
नाना इत्यस्य पुनः एतस्य विनार्थेऽपि प्रयोगः दृश्यते, पुनः अनेकप्रकारकः इत्यस्मिन् अर्थे एतस्य प्रचलितः प्रयोगः अस्ति। सम्यक् अस्ति। नानाफलैः फलति कल्पलतेव भूमिः इति नीतिशतकस्य एकं निदर्शनं दत्तमस्ति। सम्यक् अस्ति, स्पष्टं खलु? पुनः नाना इत्यस्य पृथगार्थेऽपि प्रयोगः दृश्यते। पुनः एतस्य अनेक विनार्थयोः, अनेकार्थे पुनः विनार्थे बालमनोरमाकारेण एतस्य अर्थस्वीकारः दर्शितः विद्यते, अनेकार्थे पुनः विनार्थे। ततः परम् अस्ति स्वस्ति शब्दः। कः शब्दः अस्ति? स्वस्ति शब्दः अस्ति। अयमेव अस्ति खलु, नाना अस्ति पुनः स्वस्ति शब्दः अस्ति। स्वस्ति शब्दः अपि अव्ययशब्दः अस्ति। पुनः एतस्य मङ्गलार्थे, कल्याणार्थे, सुखार्थे च प्रयोगः भवति। यथा आशीः दीयते खलु, स्वस्तिरस्तु ते। अस्तु, इत्येवं प्रकारेण रघुवंशे एतत् आशीर्वाक्यं प्रयुक्तं विद्यते। स्वस्ति भवते, शाकुन्तलेऽपि एतस्य प्रयोगः कृतः विद्यते। सम्यक् अस्ति। स्वस्ति इत्यपि पुनः सर्वादिगणे पठितमस्ति, अतः अस्यापि इत्युक्ते स्वरादिगणे पठितः अस्ति, अतः अव्ययसंज्ञकः विद्यते इति अस्माभिः ज्ञेयं। ततः परं स्वधा शब्दः अस्ति। स्वधा शब्दः अस्ति खलु, स्वधा हविर्दाने प्रयुज्यते खलु, स्वधा पितृदाने। पितॄणां कृते यदा एतस्य पितृपक्षे श्राद्धः क्रियते चेत् स्वधा इत्यस्य प्रयोगः क्रियते। पुनः सामान्येन यज्ञकर्मणि स्वाहा इति प्रयुज्यते खलु, अत्र स्वधा इति शब्दः अस्ति। स्वधा इत्यस्य अव्ययसंज्ञा पुनः स्वरादिनिपातम् अव्ययम् अनेन अस्ति। सम्यक् अस्ति। स्वधा। इतः परं कः शब्दः अस्ति अत्र? अलम्। अलम् इति शब्दः अस्ति खलु। अलम शब्दः कस्मिन् अर्थे अस्ति? अलङ्कारार्थेऽपि अस्ति। पुनः एतस्य इत्युक्ते अलङ्कारार्थे अस्ति, पुनः पर्याप्त्यर्थे अस्ति, सामर्थ्यर्थे अस्ति। अलम शब्दस्य प्रयोगः अस्ति। एतस्य कृते पंक्तिः अत्र दत्ता अस्ति, भूषण पर्याप्ति शक्ति वारण निषेधेषु। सम्यक् एतेषु अर्थेषु भूषणार्थे अस्ति, पर्याप्ति अर्थे अस्ति, शक्ति अर्थे अस्ति, वारणार्थे अस्ति, निषेधार्थे च वर्तते अलम शब्दः। सम्यक् अस्ति। अस्तु, एतस्य भूषणार्थे यथा प्रयोगः अत्र कृतः विद्यते नीतिश्लोके, वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते। अलम करोति इति अस्ति खलु, अतः इत्युक्ते सुसज्जितं करोति इत्यर्थः अस्ति अत्र। पुनः सामर्थ्यार्थे रघुवंशे प्रयोगः अस्य दर्शितः अस्ति, तस्या लभेशा क्षुधितस्य तृप्त्यैः। तस्या भगिनी, आं वदन्तु। वर्णेका वो उक्तवती, तर्हि कस्मिन् ग्रन्थे एतस्य सूक्तिः वर्तते? नीतिश्लोके अस्ति, वाण्येका समलङ्करोति। सम्यक् अस्ति। अस्तु। पुनः इत्युक्ते निषेधार्थे रघुवंशे अस्य प्रयोगः अस्ति, अलम महीपाल तव श्रमेण इत्येवं प्रकारेण काचित् पंक्तिः अस्ति। तत्र पुनः निषेधार्थे अवरोधार्थे अलम शब्दस्य प्रयोगः अस्ति। इत्येवं प्रकारेण एतस्य अर्थः अस्माभिः ज्ञेयः। ततः परं कः शब्दः अस्ति? अलम इत्यनन्तरं वषट् शब्दः अस्ति। वषट् शब्दः अस्ति खलु। वषट् पुनः श्रौषट् वौषट् इत्यपि पठितम् अस्ति। अस्तु, पुनः वारण इत्यस्य अर्थः कः? वारण निवारणं क्रियते खलु। अस्तु, वारणं निवारणं समानः अर्थः अस्ति। सम्यक् अस्ति। वषट् अस्ति, श्रौषट् अस्ति, वौषट् अस्ति। पुनः एतस्यापि प्रयोगः देवतानां कृते हविर्दानाय क्रियते। यथा वषडस्तु तुभ्यं यजुर्वेदे एषा पंक्तिः अस्ति। पुनः ऐतरेय ब्राह्मणे ऋग्वेदे च एतस्य बहुधा एतेषां प्रयोगः अस्ति। श्रौषट् वौषट् पुनः वषट् इत्यस्य। वौषट् इत्यस्य यथा ऐतरेय ब्राह्मणस्य दत्तमस्ति, सोमस्त्याग्ने बिः वौषट्। सम्यक् एषः प्रयोगः अत्र वौषट् इत्यनेन दत्तमस्ति। पुनः श्रौषट् इत्यस्य अस्तु श्रौषट् पुरोऽग्निम्
एतत् ऋग्वेदस्य उदाहरणं दत्तमस्ति। पुनः एतेषां त्रयाणामपि प्रयोगः कदा अस्ति? देवतानां कृते हविर्दानाय। वषट्, श्रौषट्, वौषट् अस्ति खलु? महोदय वसट् इति शब्दस्य प्रयोगः किम्? न्यासे भवति। अस्त्राय किमिति? नितत्राय वषट् इति। वसट् कथमस्ति न्यासे भवति। यथा दुर्गा सप्तती पाठं क्रियते तदा। अस्त्राय फट् वषट् अपि अस्ति तत्र, तर्हि आम्। तस्यापि प्रयोगः अस्ति, एतदपि वक्तुं शक्नुमः। हविर्दानाय तु क्रियते एव। वषट् इत्यस्य न्यासाय अपि अस्ति, एतद् वक्तुं शक्नुमः। पुनः वौषट् अस्ति खलु? सम्यक् अस्ति। अस्तु, अग्रे चलामः इदानीम्। इतः परं कः शब्दः अस्ति? अन्यत्। एतत् शब्दः अस्ति खलु? अन्यत्। अन्यत् एतस्य अस्माकं स्पष्टः एव अस्ति अर्थः। तद् विना एतद् भवति खलु? तद् अतिरिक्तम् एतस्मिन् अर्थे भवति खलु अन्यत् इत्यस्य प्रयोगः। अन्यः अथवा पुनः एतस्मिन् प्रयोगे पुनः एतद् अतिरिक्तम्, अस्मिन् प्रयोगे पुनः अन्यत् इत्यस्य प्रयोगः अस्ति। पुनः एतस्य सामान्यं गणरत्न इति पुस्तकस्य उदाहरणम् अत्र दत्तमस्ति। देवदत्त आयातो अन्यच्च यज्ञदत्तः, अपि च यज्ञदत्तः इत्येवं प्रकारेण अस्य प्रयोगः दृश्यते। सम्यक् अस्ति, वक्तुं शक्नुमः खलु अन्यत् इति। ततः अन्यार्थे इति सामान्येन निर्देशः अपि विद्यते तस्य। ततः परं कः शब्दः अस्ति? अस्ति इत्यर्थः। विद्यमानार्थे पुनः इत्युक्ते सत्तार्थे अस्ति शब्दस्य अस्ति इति अव्ययपदमपि विद्यते। विद्यमानता इत्यस्मिन् अर्थे अस्ति शब्दः अव्ययशब्दः अपि विद्यते। सम्यक् अस्ति। सत्तायाम् अन्यत् अस्ति पुनः अस्ति। अस्तु, सम्यक् अस्ति। अस्ति शब्दः अस्ति। ततः परं कः शब्दः अस्ति? ततः परं अत्र एका पङ्क्तिः आगता अस्ति, विभक्तिस्वर प्रतिरूपकाश्च इत्येवं कृत्वा। अत्र अस्ति खलु पङ्क्तिः? क्षणमेकम्, अत्र नास्ति। तत्र नास्ति। अस्तु, अपांशु क्षमा तत् क्वचित् क्वचित् दत्तम् अस्ति, अत्र नास्ति। अस्तु, त्यजामः तर्हि। सम्यक् अस्ति। इतः परं कः शब्दः अस्ति? अस्ति इत्यनन्तरम् अपांशु इति शब्दः अस्ति। अपांशु उपांशु अस्ति। उपांशु अस्ति। उपांशु अस्ति, अपांशु नास्ति, उपांशु अस्ति। सम्यक्, उपांशु। उपांशु अर्थात् एकान्ते। सम्यक्, उपांशु एतस्य अर्थः भवति एकान्तः, रहसि। सम्यक् अस्ति, उपांशु। इतः परं कः शब्दः अस्ति? उपांशु। एतस्य पुनः एतस्य प्रयोगम् अत्र द्रष्टुं शक्यते अस्माभिः। रघुवंशस्य प्रयोगः दत्तः अस्ति। परिचेतुम् अपांशु धारणां कुशपूतम् इत्येवं कृत्वा काचित् पङ्क्तिः अस्ति। तर्हि उपांशु इत्यस्य एकान्तार्थः तत्रापि विद्यते। ततः परं क्षमा इति शब्दः अस्ति, यस्य प्रयोगः अस्माभिः क्रियते। क्षमा करोतु भवान् इत्येवं प्रकारेण कश्चनापि प्रयोगः एतस्य कर्तुं शक्यते। प्रचलितः अर्थः यः अस्य अस्माभिः ज्ञायते स एव अर्थः अस्ति। सम्यक् अस्ति। क्षमा क्षान्तौ इत्येवं प्रकारेण अस्य निर्देशः अस्ति। ततः परं कः शब्दः अस्ति? विहायसा। एतदस्ति खलु अपांशु। उपांशु इतः परं क्षमा इति शब्दः अस्ति। ततः परं कः शब्दः अस्ति? विहायसा। विहायसा। विहायसा इत्यस्य अर्थः भवति आकाशः। विहायसा इति अव्ययशब्दस्य अर्थः अस्ति आकाशः। सम्यक्, एतस्य पुनः प्रयोगः अस्माभिः हेमचन्द्रव्याकरणे प्रायः एतस्य निदर्शनं दत्तमस्ति। एतत् विहायसा पश्य विहङ्गराजम् इत्युक्ते आकाशे पश्य विहङ्गराजम् इत्येवं प्रकारेण अस्य अर्थः अस्ति। सम्यक् अस्ति। विहायसा। इतः परं कः शब्दः अस्ति?
दोषा दोषा। सम्यक्। दोषा इत्यस्य रात्रिः इत्यर्थः भवति। सम्यक्। रात्रि। दोषा शब्दस्य कः अर्थः? रात्रिः। रात्रौ दोषा शब्दस्य प्रयोगः क्रियते इत्येवम् अर्थनिर्देशः अस्ति। पुनः एतस्य इत्युक्ते महाभाष्येपि प्रयोगः अस्ति, दोषामन्यम् अहः। सम्यक्। दोषामन्यम् अहः इत्येवं प्रयोगः दोषा शब्दस्य अत्र कृतः वर्तते। पुनः दोषापि नूनम् अहिमांशुरसौ किलेति, अयमपि प्रयोगः क्वचित् दृश्यते। अत्रापि रात्र्यर्थे अस्य प्रयोगः द्रष्टुं शक्यते। ततः परं कः शब्दः अस्ति? मृषा इति। मृषा इत्यस्य कः अर्थः भवति? मिथ्या। मिथ्या इत्यस्मिन् अर्थे मृषा इत्यस्य प्रयोगः क्रियते। सम्यक् अस्ति। ततः परं मिथ्या इत्यपि दत्तमस्ति। असत्यार्थे मृषा मिथ्या वा द्वयोः अपि प्रयोगः अस्ति। मृषा इतः परं मिथ्या शब्दः अपि अस्ति खलु। मृषा शब्दस्य प्रयोगः भवतु, मिथ्या शब्दस्य वा प्रयोगः भवतु, समानः अर्थः, किन्तु द्वयोः वितथे अपि अर्थे भवति वा? किमिति? वितथे। मितथि अर्थात्? अहं न जानामि वितथे इति। वितथे इत्युक्ते व्यथनं भवितुम् अर्हति, दुःखं। वितथे, वितथ शब्दस्य प्रयोगः एतद् भवितुम् अर्हति। क्षणमेकम्। एतद् लिखितं तु अस्ति, मृषा मिथ्या इदं द्वयं वितथे। एतत् बालमनोरमाकारेणापि लिखितमस्ति। क्षणमेकं पश्यामः। वितथे। वितथम् अर्थात् मिथ्या इत्ययमेव अर्थः अस्ति वितथम् इत्यस्यापि। अतः समानार्थकः शब्दः प्रयुक्तः अस्ति इति वक्तुं शक्नुमः। वितथे अर्थात् मिथ्यार्थे, असत्यार्थे। पर्यायशब्दः अस्ति। मृषा वदामः, मिथ्या वदामः, वितथं वदामः, समानः अर्थः अस्ति। सम्यक्। अतः इदं द्वयं वितथे इति अपरः शब्दः प्रयुक्तः विद्यते। किन्तु इत्युक्ते वितथ शब्दः भवतु अथवा मृषा शब्दः भवतु, द्वयोः कृते सरलः शब्दः मिथ्या अस्ति खलु, अस्माभिः ज्ञायते। अतः त्रयमपि शब्दत्रयमपि समानार्थकम् अस्ति इति अस्माभिः वक्तुं शक्यते। सम्यक् अस्ति। ततः परं कः शब्दः अस्ति? मुधा। मुधा इत्यस्य कः अर्थः भवति? व्यर्थे एव एतद् वदामः खलु, व्यर्थम् एव एतत् कार्यं क्रियते। तर्हि व्यर्थम् एव इत्यस्मिन् अर्थे मुधा इत्यस्य प्रयोगः क्रियते। सम्यक् अस्ति। मुधा। पुनः एतस्य वैराग्यशतकस्य उदाहरणं दत्तमस्ति। रात्रिः सैव पुनः स एव दिवसो मत्वा मुधा जन्तवः। इत्युक्ते व्यर्थम् एव जन्तवः इतस्ततः एतत् आमनन्ति। रात्रिः अपि सा एव भवति, पुनः दिवसः अपि स एव भवति, किन्तु तेषाम् आचरणं परिवर्तते, व्यर्थैव। सम्यक् अस्ति। व्यर्थम् एव इत्यस्मिन् अर्थे मुधा शब्दस्य प्रयोगः। ततः परं पुरा शब्दः अस्ति। पुरा इत्यस्य प्राचीनकालार्थे प्रयोगः अस्ति खलु। पुरा। पुरा अविरते, चिरातीते, पुनः भविष्यदासन्ने च। एतस्य इत्युक्ते त्रिषु अर्थेषु पुरा शब्दस्य प्रयोगः अस्ति। प्राचीनकाले यः कालः व्यतीतः तस्मिन् अर्थेपि अस्ति, पुनः निकटभविष्यकालेपि अस्ति। एतस्य उदाहरणम् अस्माभिः द्रष्टुं शक्यते। आलोके ते निपतति पुरा सा बलिव्याकुला वा। एतद् मेघदूतस्य इयं पङ्क्तिः अस्ति। अत्र पुनः निकटभविष्यकाले एतस्य प्रयोगः अस्ति पुरा इत्यस्य। सम्यक् अस्ति। पुनः प्रबन्ध क्रिया सातत्येपि एतस्य प्रयोगः दृश्यते। यथा गणरत्नस्य उदाहरणं दत्तमस्ति। उपाध्यायेन स्म पुराधीयते इत्युक्ते पुनः पुनः अधीयते इत्येवं प्रकारेण अत्र प्रयोगः क्रिया सातत्यार्थे अस्य प्रयोगः अस्ति। क्रियायाः वारं वारम् आवृत्तिः। सम्यक्। पुरा शब्दः अस्ति। प्रचलितः कः अर्थः अस्य? प्राचीनकाले इति अस्माभिः ज्ञायते खलु, प्रचलितार्थः पुरा। सम्यक्। ततः परं मिथः शब्दः अस्ति। मिथो एतद् अस्ति खलु।
मिथो, पुरा अस्ति पुनः मिथो। मिथो इत्यस्य कः अर्थः? मिथो। मिथो इत्येव पाठः अस्ति। अस्यापि एकान्ते इत्यस्मिन् अर्थेऽपि प्रयुज्यते अयं, पुनः परस्परम् इत्यस्मिन् अर्थेऽपि मिथो इति प्रयोगः क्रियते। सम्यक् अस्ति? एतस्य वार्तिकसूत्रे अपि आयाति इयं वदन्तु। शब्दः ऋ वर्णोरन्तः सावर्ण्यम् इति। मिथः सावर्ण्यं वाच्यं, परस्परं सावर्ण्यं वाच्यं। पुनः शब्दकौस्तुभेऽपि एतद् दत्तम् अस्ति, मन्त्रयन्ते मिथो। मन्त्रयन्ते मिथो अथवा अर्थात् परस्परम्। एकान्तार्थेऽपि एतस्य प्रयोगः अस्ति, पुनः परस्परार्थे एतस्य व्याकरणे प्रयोगः अस्माभिः दृश्यते। सम्यक् अस्ति? इतः परं पुनः मिथस् शब्दः अस्ति। सः मिथः यः अस्ति खलु, मिथो इति भिन्नः ओकारान्तः शब्दः एव अस्ति। पुनः मिथस् शब्दः अग्रे यः पठितः तस्य पुनः मिथः इति प्रयोगः क्रियते। सम्यक् अस्ति? इतः परं गणे पश्यन्तु, मिथस् इति पठितः खलु, मिथो इत्यपि आनुपूर्वी अस्ति, पुनः मिथस् इत्यपि अस्ति। मिथस् इत्यस्य पुनः सकारान्तत्वात् सुप्रत्ययः, तस्य लुक्, पुनः सकारस्य ऋत्वविसर्गः। मिथः इति प्रयोगः क्रियते खलु, मिथः। मिथः सावर्ण्यं वाच्यम्, अस्य प्रयोगः अस्ति तत्र। सम्यक्? पुनः मिथो इति भिन्नः, मिथो इति आनुपूर्वी प्रयोगः एव अस्ति। सम्यक्? पुनः द्वयोः अर्थः समानः अस्ति। मिथस् इत्यस्यापि पुनः मिथस् इत्यस्य केवलं परस्परार्थे प्रयोगः अस्ति, पुनः मिथो इत्यस्य एकान्तार्थेऽपि प्रयोगः अस्ति, परस्परार्थेऽपि प्रयोगः दृश्यते। अस्तु, सम्यक् अस्ति? यथा एतद् यद् उदाहरणम् इदानीम् उक्तं, मन्त्रयन्ते मिथो, एतस्य पुनः परस्परार्थे इति प्रयोगः अपि कर्तुं शक्यते, पुनः एकान्ते मन्त्रणा क्रियते इत्यपि वक्तुं शक्नुमः खलु। परस्परम् एकान्ते मन्त्रणा क्रियते तदपि वक्तुं शक्नुमः। अस्तु, सम्यक् अस्ति? तर्हि मिथो इत्यपि भिन्नम् अव्ययपदम् अस्ति, पुनः मिथस् इति अस्ति, तस्य मिथः इति प्रयोगः क्रियते। ततः परं प्रायस् शब्दः अस्ति। प्रायस् शब्दः अस्ति। प्रायस् इत्यस्य कथं प्रयोगः क्रियते? प्रायः क्रियते खलु। प्रायस् सकारस्य ऋत्वविसर्गः तत्रापि भवति, पुनः प्रायः एवं। पुनः सम्भवतः इत्यस्मिन् अर्थे, पुनः इत्युक्ते बहुवारम् इत्यस्मिन् अर्थेऽपि प्रायः एतस्य प्रयोगः दृश्यते। बाहुल्ये इति दत्तमस्ति सामान्येन, किन्तु सम्भावनार्थेऽपि प्रायः एतस्य प्रयोगः भवत्येव। अस्माभिः एतस्य प्रयोगः ज्ञायते। प्रायस् शब्दः अस्ति, अस्य प्रायः इति प्रयोगः क्रियते। सम्यक् अस्ति? ततः परं कः शब्दः अस्ति? मुहुस् शब्दः अस्ति। मुहुस् शब्दः, एतस्य कथं प्रयोगः क्रियते? अयमपि सकारान्तः अस्ति। मुहुस्, मुहुः इति प्रयोगः क्रियते खलु। मुहुस् सकारः अस्ति, अस्यापि विसर्गः मुहुः। सम्यक् अस्ति? मुहुः एतस्य पुनः इत्युक्ते वारं वारम् इत्यस्मिन् अर्थे प्रयोगः भवति। मुहुर्मुहुः एषः प्रयोगः अस्माभिः ज्ञायते। वारं वारम् इत्यस्मिन् अर्थे मुहुस् इत्यस्य प्रयोगः अस्ति। पुनरर्थे पुनः मुहुः समानार्थकः शब्दः इति अस्माभिः वक्तुं शक्यते। अस्तु महोदय, आं वदन्तु। अत्र अर्थवत्वात् प्रातिपदिकसंज्ञा क्रियते। अर्थवत्वात् एव क्रियते। सम्यक् अस्ति? आम्। यतोहि एतत् गणे पठितः अस्ति खलु, अतः अर्थवान् अस्ति इति कल्पना क्रियते। पुनः एतस्य अर्थनिर्देशः अपि विद्यते एव। एषः अर्थः एव चर्च्यमानः खलु अस्माभिः, अर्थवत्वात् एव एतस्य प्रातिपदिकसंज्ञा क्रियते। सम्यक् अस्ति? आम्। ततः परं पुनः कः शब्दः अस्ति? प्रवाहुकम्। प्रवाहुकम् एतदस्ति खलु, ऊर्ध्वार्थे पुनः समानकाले एतस्य प्रयोगः अस्ति। समानकाले पुनः ऊर्ध्वार्थे एतस्य प्रयोगः अस्ति प्रवाहुकम् इत्यस्य। एतस्य प्रयोगः अल्पं दृश्यते अस्माभिः, इत्युक्ते अध्ययनकाले केनचित् श्रुतमस्ति न वा, किन्तु एतस्य प्रयोगः अस्ति प्रवाहुकम्। गणरत्नस्यैव अत्रापि पङ्क्तिः दत्ता अस्ति, पुनः कण्ठकसंहिता एका अस्ति, तत्र एतस्य प्रयोगः दृश्यते। सम्यक् अस्ति? अपरिचितः ग्रन्थः अस्ति।
पुनः एतस्य अग्रे प्रवाहिका इत्यपि शब्दः अस्ति, अत्रैव पठितः। प्रवाहुकं प्रवाहिका द्वयोः पुनः समानः एव अर्थः अस्ति। कः अर्थः अस्ति? तस्मिन्नेव समये समानकाले पुनः ऊर्ध्वार्थे अस्यापि प्रयोगः अस्ति। प्रवाहिका एतदस्ति। इतः परं कः शब्दः अस्ति? आर्यहलम् एतदस्ति खलु। आर्यहलम्, आर्यहलम् एतस्य बलपूर्वकम् इत्यस्मिन् अर्थे प्रयोगः अस्ति। आर्यहलम्, आर्यहलम् बलपूर्वकम् इत्ययम् अर्थः अस्ति। पुनः अभीक्ष्णम्, अभीक्ष्णम् एतदस्ति वारं वारं पुनः पुनः इत्यस्मिन् अर्थे अभीक्ष्ण शब्दः अस्ति। अभीक्ष्णम् तस्यैव पुनः आभीक्ष्णे इत्येवं प्रयोगः क्रियते। अभीक्ष्णस्य भावः आभीक्ष्ण्य इत्येवं प्रयोगः निर्मीयते पुनः। सम्यक् अस्ति। अभीक्ष्णं वारं वारं पुनः पुनः। ततः परं कः शब्दः अस्ति? अभीक्ष्णं साकं साकम् इत्यस्य प्रयोगः अस्माभिः ज्ञायते खलु। तेन साकं गच्छति, तेन सह गच्छति, सहार्थे साकम् इत्यस्यापि प्रयोगः अस्ति। ततः परं सार्धम् इति शब्दः अस्ति। सार्धम् इत्यपि समानार्थकः। साकं सार्धं वा वदामः, समानार्थकः शब्दः अस्ति। सम्यक् अस्ति। पुनः अनयोः योगे तृतीया विभक्तिः भवति, सह युक्ते अप्रधाने अनेन। सम्यक् अस्ति। यतोहि सः शब्दः न गृह्यते, सहार्थः गृह्यते तत्र। अतः साकं सार्धम् अनयोः योगेपि तृतीया विभक्तिः भवति। सम्यक् अस्ति। अग्रे चलामः इदानीं। ततः परं पुनः नमस् शब्दः अस्ति। नमः, नमः इति शब्दः प्रयुज्यते खलु अस्माभिः, सः अपि अव्ययशब्दः अस्ति। नमस् इति शब्दः अस्ति, तस्य पुनः अव्ययसंज्ञा अस्ति स्वरादिगणपाठकारणात्। पुनः नमः इत्यस्य योगे का विभक्तिः भवति? चतुर्थी। सम्यक् अस्ति। नमः स्वस्ति स्वाहा अलम वषडि योगाच्च एतदस्ति खलु। पुनः नमस्कारार्थे एव नमः इत्यस्य प्रयोगः अस्ति, स एव शब्दः। ततः परं हिरुक् शब्दः अस्ति। कः शब्दः अस्ति? हिरुक्। हिरुक् इत्यस्य विनार्थे समीपार्थे प्रयोगः दृश्यते, वर्जनार्थेपि प्रयोगः दृश्यते। सम्यक्। वर्जनार्थे तस्य प्रयोगः प्रचलितः वर्तते। पुनः एतस्य इत्युक्ते विनार्थे समीपार्थेपि क्वचित् क्वचित् प्रयोगः दर्शितः विद्यते। आं वदन्तु। अलका भगिनी वदन्ति किं? भुवाद्वयो धातवः इति एकं सूत्रमासीत्, तदा एतस्य किञ्चित् उदाहरणं दत्तवती। एतस्य इत्युक्ते किं तत् अहं न जानामि। मुखात् निर्गतं, किन्तु एतत् नासीत्। वस्तुतः तद् भू शब्दः आसीत्। न भुवाद्वयो, भुवाद्वयो वा किमपि उक्तवती अहं किञ्चित्। तत्र अयं विषयः आसीत्, भू प्रभृति भवतु, पुनः वा सदृशः अथवा अर्थात् क्रियावाचकः अपि। भूसदृशः इत्युक्ते भू सत्तायाम् एधवृद्धौ एते ये पठिताः धातुपाठे। पुनः वा सदृशः इत्युक्ते क्रियावाचकः अपि भवतु। तर्हि भू इति भूमिवाचकः, भूमेः पर्यायवाचकः शब्दः यः भू भवति, पृथिव्याः पर्यायः, तस्य चर्चा कृता आसीत्। हिरुक् इत्यस्य तत्र प्रसङ्गः नासीत्, तत् उक्तं किन्तु तत् पुनः निवारितम् आसीत्। मयापि स्मर्यते सः प्रसङ्गः अस्ति तत्र। वस्तुतः उदाहरणं भूप्रभृतिषु अस्ति, किन्तु वा सदृशः नास्ति। क्रियावाचकः पृथिव्याः यः पर्यायशब्दः सः क्रियावाचकः नास्ति, अतः तस्य धातुसंज्ञा नास्ति। द्वयमपि अपेक्षितमस्ति, एकेनैव कार्यं न चलति। महोदय, नमः इति शब्दस्य अर्थः वैयाकरणभूषणसारे दत्तं। कः अर्थः? अपकृष्टज्ञानबोधनानुकूलो व्यापारः स्वरादिपठितनमः शब्दार्थः इति। पुनः वदन्तु। अपकृष्टत्वज्ञानबोधनानुकूलो व्यापारः स्वरादिपठितनमः शब्दार्थः इति। पश्यन्तु, अत्र कश्चनापि विशेषः नास्ति। एतदुक्तं खलु, अपकृष्टार्थप्रकारक ज्ञानानुकूलो व्यापारः इत्युक्ते वयं कञ्चन नमस्कारं वदामः, नमः इत्येवं
शिरसि अधः करणव्यापारः, शरीरस्य कश्चन व्यापारः भवति, तर्हि अस्माकम् अभिप्रायः कः भवति तत्र? भवान् मदपेक्षया ज्येष्ठः अस्ति इत्येव सूचयितुं नमस्कारः क्रियते खलु। तदेव अत्र उक्तम् अस्ति, अपकृष्टार्थप्रकारकबोधानुकूलः व्यापारः इत्युक्ते अहं भवदपेक्षया अपकृष्टः अस्मि, भवान् मदपेक्षया उत्कृष्टः अस्ति। एतद् अनुकूलः यः व्यापारः अस्ति, एतद् बोधयितुं यः व्यापारः क्रियते स एव नमः शब्दार्थः अस्ति। सम्यक्, नमस्कारस्य स एव अभिप्रायः। पुनः द्वितीयः यः अंशः दत्तः अस्ति सः तु स्वरादिगणपठितत्वम् इत्युक्ते स्वरादिगणे सः पठितः अस्ति, अयमपि तस्य कश्चन अर्थः तत्र निर्दिष्टः। एषः उच्यते पुनः परिष्कारः। सम्यक्, तत्र विशेषः आं वदन्तु। मित्रेण सह अपि नमो नमः इति क्रियते। हाँ, मित्रेण सह अपि क्रियते, नमो नमः इति क्रियते, अस्माभिः व्यवहारवशात् क्रियते, किन्तु नमस्कारः कदा क्रियते? यदि कश्चन मदपेक्षया श्रेष्ठः नास्ति इत्युक्ते अहं समादरं यच्छामि, एतदेव अस्ति खलु नमस्कारकरणस्य अभिप्रायः। मया समादरः दीयमानः अस्ति, समादरः कस्य क्रियते? ज्येष्ठस्य, श्रेष्ठस्य। तत् स्वीकृत्य पुनः एवम् अर्थः अत्र कश्चन परिष्कृतः विद्यते एतस्य। सम्यक् अस्ति। अपकृष्टः इत्युक्ते निकृष्टः न, अहं हीनः इति न, भवान् ज्येष्ठः अस्ति, भवान् सुयोग्यः अस्ति, अहं भवतः समादरं करोमि इत्येवम् अभिप्रायः भवति तत्र। सम्यक् अस्ति। पुनः शुभा भगिनी किं वदन्ति? एतत् पङ्क्तिः कुत्र अस्ति इति न ज्ञातं। तत् पङ्क्तिः कुत्र अस्ति शिवांशुजी? वैयाकरणभूषण सार इति ग्रन्थे। अस्तु, भूषणसारे अस्ति। भूषणसारे अपि कस्मिन् प्रकरणे दत्तम् अस्ति? अहं तु काव्यप्रकाशे एव व्याख्यायाम् अस्य। अस्तु, काव्यप्रकाशे अस्ति, तस्य मूलपङ्क्तौ अपि द्रष्टुं शक्नुमः, चिन्ता नास्ति। अस्तु, सम्यक् अस्ति। पुनः अग्रे चलामः। इतः परं नमस् शब्दानन्तरं पुनः कः शब्दः अस्ति? हिरुक् शब्दः अस्ति। हिरुक् इत्यस्य वर्जनार्थे प्रयोगः। आं वदन्तु। शिवास भ्राता अहं वदामि, तस्य चित्रं स्वीकृत्य ग्रूप् मध्ये प्रेषयतु। प्रेषयिष्यन्ति शिवांशजी? आम्। अस्तु अस्तु। पुनः हिरुक् इति शब्दः अस्ति, हिरुक् इत्यस्य पुनः वर्जनार्थे प्रयोगः दृश्यते। सम्यक् अस्ति। पुनः समीपार्थेपि एतस्य प्रयोगः दर्शितः विद्यते, यथा पर्वतस्य हिरुङ् नदी, पर्वतस्य समीपं नदी वर्तते, हिरुक् इत्यस्य तस्मिन् अर्थेपि। तिरोहितार्थेपि प्रयोगः दर्शितः अस्ति। पुनः अमरकोशे एतस्य अर्थनिर्देशः अस्ति, पृथग् विना अन्तरेण तेर् हिरुक् नाना च वर्जने इत्येवं प्रकारेण अमरकोशस्य पङ्क्तिः अस्ति। तत्रापि हिरुक् इत्यस्य अर्थनिर्देशः अस्ति। इतः परं पुनः धिक् शब्दः अस्ति। धिक् त्वाम् इत्येवम् अस्ति खलु प्रयोगः धिक्कारार्थे। सम्यक्, स एव शब्दः अत्र अस्ति, धिक् शब्दः। सम्यक्। पुनः अथ शब्दः अस्ति। अथ इत्यस्य आरम्भार्थे प्रयोगः भवति, पुनः मङ्गलार्थेपि एतस्य प्रयोगः अस्ति। अथ शब्दानुशासनम् इति महाभाष्यस्य आदिमा पङ्क्तिः खलु। अथ शब्दः मङ्गलार्थेपि प्रयुक्तः, पुनः आरम्भार्थे तु प्रयोगः अस्य सर्वत्र दृश्यत एव। सम्यक् अस्ति। पुनः अम् शब्दः अस्ति। अम् इत्यस्य शीघ्रम्, अल्पम् इत्यस्मिन् अर्थे प्रयोगः दृश्यते। धिक् अथ पुनः अम् अल्पार्थे च अस्य प्रयोगः दृश्यते, किन्तु एतस्य प्रयोगः इदानीं लब्धं नास्ति। अर्थनिर्देशः तु दृश्यते, प्रयोगः न दृष्टः। शीघ्रे अल्पे च एतत् अर्थनिर्देशः अस्ति, किन्तु एतस्य प्रयोगः इदानीं दृक्पथं नायातम् अस्ति। सम्यक् अस्ति। ततः परं पुनः आम् शब्दः अस्ति। आम् अस्ति खलु, आम् एतदस्माभिः प्रतिनित्यम् उच्यते। आम् अयं शब्दः अपि अव्ययशब्दः अस्ति, स्वरादिगणे पठितः अस्ति। सम्यक्। अंगीकारार्थे आम्, अंगीकारः। पुनः प्रतां शब्दः अस्ति। यद्यपि बहवः शब्दाः न लिखिताः, चिन्ता नास्ति, भवतां पार्श्वे पुस्तकम् अस्ति, तत् द्रष्टुं शक्नुवन्ति। पुनः प्रतां शब्दः अस्ति। प्रतां शब्दस्य अर्थः भवति ग्लानिः। ग्लानिः अस्मिन् अर्थे पुनः प्रताम् इति शब्दः प्रयुज्यते। सम्यक् अस्ति। पुनः एतस्य इत्युक्ते प्रताम शब्दपूर्वक तमु धातुः क्विप्रत्ययः इत्येवं कश्चन अस्य
इत्युक्ते काचित् प्रक्रियापि एतस्य प्रकल्पिता विद्यते, पुनः एतस्यापि पाठः चिन्त्यः इत्येवं वदन्ति। प्रशान्त नकारान्त प्रतान् इति नकारान्तनिर्देशः भवतु मास्तु वा किमपि चर्चितमस्ति एवं प्रताम् इत्यस्य विषये। ततः परं प्रशान शब्दः अस्ति। प्रशान शब्दः सादृश्यार्थे अस्ति, समानार्थे तुल्यार्थे वा अस्ति। सम्यक् अस्ति प्रशान शब्दः। पुनः प्रताम् ग्लान्यर्थे प्रशान इति तुल्य सादृश्य समानार्थे पुनः प्रशान इत्यस्य यः अर्थः स एव अर्थः पुनः इतः परं प्रतान् इत्यपि पठितमस्ति क्वचित्। भवतां पुस्तकेषु अपि पठितं खलु, प्रशाम् इतः परं प्रतान् इति नकारान्तः पाठः विद्यते। प्रतान् इति समानार्थः अस्ति। प्रशान् प्रतां तुल्यार्थे सादृश्यार्थे एतस्य प्रयोगः अस्ति। अस्तु, विस्तारार्थे च एतस्य प्रयोगः अस्ति इति वक्तुं शक्नुमः। अस्तु, ततः परं कः शब्दः अस्ति? मा अस्ति, पुनः माङ् अस्ति। मा इत्यस्य निषेधार्थे अस्ति, पुनः माङ् इत्यपि निषेधार्थे एव भवति। सम्यक् अस्ति। माङ् इत्यस्यापि पुनः मा इत्येवमेव प्रयोगः क्रियते, किन्तु तत्र ङकारस्य इतसंज्ञा प्रकल्पिता विद्यते। अस्तु, मा पुनः माङ् उभयत्र मा एव अवशिष्टम् अस्ति। अस्तु, सम्यक् अस्ति। माङ् इत्यत्र ङकारस्य इतसंज्ञा अस्ति, मा इत्येव अवशिष्टम्। अत्रैव पुनः अयं गणः समाप्यते, स्वरादिगणः। ततः परं किं लिखितमस्ति? आकृतिगणोऽयम्। अस्तु, आकृतिगणः इत्यस्य कः अभिप्रायः भवति? आकृत्या गण्यते बोध्यते यः स आकृतिगणः उच्यते खलु। पुनः अत्र का आकृतिः स्वीकार्या चेत् इत्युक्ते अव्ययकार्यं येषु दृश्यते, येषु शब्देषु अव्ययकार्यं दृश्यते, किन्तु तस्य अत्र पाठः नास्ति। यथा कानिचन उदाहरणानि अपि सङ्कलितानि सन्ति बहुत्र। आकृत्या के गृह्यन्ते, एतस्य कृते अत्र दत्तमस्ति समम्। समम् इत्यस्यापि इत्युक्ते प्रयोगः क्रियते खलु सहार्थे। समम् इत्यस्य पुनः स्वरादिगणे तस्य पाठः नास्ति। समम् इत्यस्य पाठः नास्ति, अतः समम् इत्यपि तत्र स्वीकार्यः। स्वरादिगणपठितत्वात् पुनः तस्यापि अव्ययसंज्ञा, यतोहि अयं गणः आकृतिगणः अस्ति। समम् अस्ति, पुनः सपदि अस्ति। समं शब्दः सहार्थे प्रयुज्यते, पुनः सपदि शब्दः अस्ति खलु। सपदि शीघ्रमेव अस्मिन् अर्थे सपदि परम वैभवम् एतदस्ति खलु, एतत् संस्कृतभारत्याः एकस्मिन् गीते। अस्तु, सपदि शब्दः अपि प्रयुज्यते अव्ययरूपेण, किन्तु अत्र पाठः नास्ति। तथापि एतस्य अङ्गीकारः करणीयः, यतोहि अयं गणः कीदृशः अस्ति? आकृतिगणः अस्ति। तथैव भूयस्, भूयः इति प्रयोगः क्रियते खलु पुनः इत्यस्मिन् अर्थे, भूयः। सम्यक्, तस्यापि पुनः अत्र स्वीकारः कार्यः। बहवः शब्दाः सन्ति। आं वदन्तु वदन्तु शुभा भगिनी। सपदि इत्युक्ते सहार्थे, सपदि इत्युक्ते शीघ्रं तत्क्षणं। न सहार्थे समम् इत्युक्ते सहार्थे एतदस्ति। सम्यक्, पुनः सपदि इत्यस्य शीघ्रं, सहार्थे समम्। शीघ्रमेव, पुनः अकस्मात् तत्क्षणम् इत्येवं वक्तुं शक्नुमः। सम्यक्, एतस्मिन् अर्थे सपदि इत्यस्य प्रयोगः दृश्यते। पुनः भूयस् अस्ति, पुनः अर्थे अस्ति खलु, पुनः पुनः भूयः, एतस्यापि प्रयोगः क्रियते। पुनः साक्षात्। आं वदन्तु अलका भगिनी। अस्माकं पुस्तके च वा ह एतत् पश्यन्तु, एते ये शब्दाः सन्ति एते पुस्तके न सन्ति। एतत् किमर्थं गृह्यते? आकृतिगणोऽयम् इति यद् उक्तं खलु, तद् बलेन एते शब्दाः स्वरादिगणे स्वीक्रियन्ते। सम्यक् अस्ति। पुनः अग्रे यत् दत्तमस्ति खलु च वा ह, स भिन्नः गणः अस्ति, चादिगणः अस्ति। सम्यक् अस्ति।
अग्रे एतदुक्तम् अस्ति खलु स्वरादिनिपातम् अव्ययम्, तस्यापि चर्चा करिष्यते। निपातानां पुनः अग्रे चर्चा आरब्धा अस्ति। स्वरादिगणस्य अत्रैव चर्चा विरम्यते। सम्यक् अस्ति। पुनः भूयस् शब्दः अस्ति, तथैव साक्षात्, वरं, पुनः उषा, प्रकामम्, एते शब्दाः अत्र अस्माभिः अङ्गीकर्तुं शक्याः। अहं काञ्चन लिखामि, 10 शब्दाः एकत्रीकृताः सन्ति। भूयस् शब्दः अस्ति, पुनः साक्षात् शब्दः अस्ति। साक्षात् इत्यस्यापि प्रयोगः क्रियते खलु, साक्षात् तेन सह मिलितं मया, एवं प्रयोगः क्रियते खलु। साक्षात् इत्यस्यापि कोऽपि पाठः नास्ति, किन्तु आकृतिगणत्वात् अयमपि अव्ययशब्दः अस्ति इति स्वीक्रियते स्वरादिगणे अङ्गीकारेण। सम्यक् अस्ति। पुनः उषा शब्दः अस्ति, उषा शब्दस्य प्रयोगः क्रियते खलु, उषा समायाता दिवार्थे इत्युक्ते रात्रेः यदा अन्त भवति तदानीं यः कालः समायाति उषा कालः, सः अपि पुनः अव्ययशब्दः अङ्गीक्रियते, यतोहि तस्य रूपाणि न दृश्यन्ते। पुनः प्रकामं, प्रकामं यथेच्छम् इत्यस्मिन् अर्थे प्रकामम् इत्यस्य प्रयोगः अस्ति। अस्तु, एतस्यापि अङ्गीकारः क्रियते अत्र। प्रकामं यथेच्छं, यावद् इच्छा अस्ति इत्यस्मिन् अर्थे प्रकामम् इत्यस्य प्रयोगः अस्ति। पुनः अवश्यम्, अवश्यमेव अयं प्रयोगः यः क्रियते सः अपि आकृतिगणत्वात् अस्मिन्नेव स्वीक्रियते। पुनः आम् इत्यस्य स्थाने कदाचित् ओम् इत्यपि उच्यते खलु, सः अपि अत्रैव स्वीक्रियते। पुनः अजस्रम्, अजस्रं निरन्तरम्। आं वदन्तु सुमा भगिनी। तदेव ओम्, तद् अस्माकं किं मीटिङ्ग्स् भवति खलु, तदा सर्वेषाम् अङ्गीकारः अस्ति वा ओम् इति वदन्तु इति। तदेव पुनः तस्यापि अस्माभिः प्रयोगः क्रियते, किन्तु स्वरादिगणे पाठः तु नास्ति, अतः स्वरादिगणे तस्य अङ्गीकारः करणीयः। सम्यक् अस्ति। एतावता स्पष्टमस्ति। पुनः चादिगणं श्वः चर्चयामः। सम्यक् अस्ति। चादिगणस्य चर्चा श्वः करिष्यते। पुनः पश्यन्तु, निपातानां चर्चा पूर्वमपि कृता अस्ति, किन्तु एतत् तत्र प्रादिगणः तु दत्तः अस्ति। चादयो सत्त्वे प्रादयः, एतद्वयं सूत्रद्वयम् आसीत् खलु, तदानीं निपातसंज्ञाविधायकं। तत्र प्रादिगणः तु मूले दत्तः आसीत्, किन्तु चादिगणः तत्र न दत्तः आसीत् मूले, अतः चादिगणस्य पाठः इदानीं कृतः विद्यते। सम्यक् अस्ति। अस्तु महोदय। प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति, नो चेत् अत्रैव विरमामः। किमिति